श्री गुरुभ्यो नमः। अस्माभिः एतावता किं गृहीतम्? आकारस्य अचिपरे कीदृशः सन्धिर्भवति। आकारस्य आकारे परे सवर्णदीर्घः भवति। आकारस्य इकारादिषु चतुर्षु वर्णेषु परेषु गुणसन्धिर्भवति। एकारादिषु चतुर्षु वर्णेषु परतः वृद्धिः सन्धिर्भवति इति ज्ञातम्। एवञ्च आकारस्य अचिपरे किं भवति इति पूर्णतया ज्ञातम्। इतः परम् इकारस्य अचिपरे कः सन्धिः एतत् जानीमः। तत्र सूत्रं वर्तते इको यणचि। सूत्रे पदच्छेदः करणीयः। इकः यण् अचि। इकः इति षष्ठ्येकवचनान्तम्, यण् इति प्रथमायाः एकवचनं, प्रथमैकवचनान्तं पदम्। अचि इति सप्तम्येकवचनान्तं पदम्। इक् यण् अच् एते शब्दाः प्रत्याहाराः। इक् इत्यत्र इ उ ऋ ल एते चत्वारः वर्णाः इक् शब्दवाच्याः। यङ् इत्यत्र य व र ल यवरट् लण् हकारः नास्ति। य व र ल एते चत्वारः वर्णाः यण् शब्दवाच्याः। अचि इत्यत्र अच् शब्दवाच्याः के भवन्ति अ इ उ ऋ ल ए ओ ऐ औ एते वर्णाः अच् शब्दवाच्याः। पदार्थः ज्ञातः, अन्वयः ज्ञातव्यः, वाक्यार्थः ज्ञातव्यो भवति। अत्र संहितायाम् इति अनुवृत्तिः अस्ति, अधिकारः वर्तते। संहिता इति शब्दस्य अर्थः कः? एतदर्थं संहिता संज्ञासूत्रम् अस्माभिः ज्ञातव्यमस्ति। तत्सूत्रं भवति परसन्निकर्षः संहिता। परः सन्निकर्षः संहिता। संहिता इति संज्ञा, तस्य अर्थबोधनार्थं परसन्निकर्षः इति। परसन्निकर्षः एव संहिता इति शब्देन उच्यते। परः सन्निकर्षः, परः इति अतिशयितः, सन्निकर्षः इति सन्निधिः। सन्निधिः इत्युक्ते द्वयोः इति अवश्यं लभ्यते। केवलम् एक एव पदार्थश्चेत् तत्र सन्निधिः इत्यस्य अर्थः नास्ति। द्वयोः समीपस्थता सन्निधिः। सामीप्यम् आपेक्षिकं भवति। बहुदूरे यद् वर्तते तदपेक्षया अल्पे दूरे विद्यमानोऽपि पदार्थः समीपस्थितो भवति। तदपेक्षयापि समीपस्थो यः तम् अपेक्षया अयं दूरस्थः भवति। एवञ्च सन्निकर्षः सन्निधिः इति उच्यते चेत् तत्र अस्माभिः सीमा काचन निर्धारणीया। तत्र उच्यते परसन्निकर्षः, अतिशयितः सन्निधिः। कयोः? वर्णयोः। द्वयोर्वर्णयोः यत्र अतिशयितः सन्निधिर्भवति तादृशसन्निधिः एव संहिता इति शब्देन उच्यते। संहिता इति तस्यैव संज्ञा। अतिशयितः सन्निधिः कः भवति इत्युक्ते अवर्जनीयः यः कालः मध्ये वर्जयितुमेव न शक्यते, तदपेक्षया अधिककाल व्यवधान अभावः। अवर्जनीय काल अधिककाल व्यवधानाभावः सन्निधिः इति तस्य परिष्कृतं रूपं।
किञ्चित् अणुमात्रकालः मध्ये भवत्येव, अन्यथा उच्चारणमेव कर्तुं न शक्यते। अतः द्वयोर्वर्णयोः उच्चारणस्य मध्ये किञ्चित् वर्तते, अवकाशः भवति, परन्तु सः सह्यते। तदपेक्षया अधिककालव्यवधानं नास्ति चेत् तदा संहिता संहिता भवति। इयं संहिता कुत्र कुत्र अवश्यं कर्तव्या इत्यत्र निर्देशः वर्तते, व्यवस्था वर्तते। पूर्वमपि कदाचित् उक्तं, संहिता एकपदे नित्या। एकं यत् पदं वर्तते तत्र संहितां विना न वक्तव्यं। मध्ये अनावश्यकतया कालव्यवधानं न करणीयम् उच्चारणावसरे। एवञ्च संहिता एकपदे नित्या। नित्या धातूपसर्गयोः। धातुः उपसर्गः इति पृथगेव पदद्वयं पृथक् वर्तते इति कृत्वा स्वेच्छया उपसर्गस्य अनन्तरं किञ्चित् विरामं दत्वा धातुः न वक्तुं शक्यते, उच्चारयितुं न शक्यते। अतः तत्रापि संहिता नित्या। नित्या समासे समस्तपदं यद् भवति तत्र समस्तपदम् एकप्रयत्नेनैव उच्चारणीयम्। तत्र पूर्वपदम् उच्चार्य किञ्चित् विरामं दत्वा अनन्तरम् उत्तरपदस्य उच्चारणं नेष्यते। परन्तु सौकर्यार्थं समस्तपदे अस्माभिः क्रियते तथा बहुषु स्थलेषु। अन्यथा बोद्धुः श्रोतुः बोधे क्लेशः स्यात्, सः मा भूत् इति कृत्वा दीर्घसमासस्थले विच्छिद्य विच्छिद्य उच्चारणं क्रियते। तत् सौकर्यार्थम् अनुज्ञायते। वस्तुतः समासेऽपि संहिता नित्या। एतद् भिन्नस्थले संहिता वक्तुर्विवक्षाम् अपेक्षते। सः इच्छति चेत् संहितां कर्तुं शक्नोति, मध्ये विरामं दातुमपि शक्नोति। एतद् भिन्नस्थले इति स्थितिः। इदानीं संहितायाम् इत्यधिकारः अत्र अस्ति। अत्र परिभाषासूत्रद्वयम् अस्माभिः ज्ञातव्यमस्ति। एतस्य इको यणचि इति विधिसूत्रस्य अर्थावबोधार्थं परिभाषाद्वयम् अपेक्ष्यते। षष्ठी स्थाने योगा इति एकं सूत्रं। पूर्वं कदापि उक्तं वा इदं सूत्रम्? अस्य अर्थवर्णनं जातं वा? जातं। तथापि तर्हि स्मारयामि। इकः इति षष्ठ्यन्तम् इति उक्तं। षष्ठ्याः अर्थः कः? सम्बन्धः। शेषे षष्ठी। इकः इक् इति प्रातिपदिकार्थः वर्तते खलु, प्रकृत्यर्थः। तस्य केनचित् सम्बन्धं बोधयति इयं षष्ठी। कः सम्बन्धः बोध्यते? न ज्ञायते। इदानीं कोऽपि निर्णयः नास्ति अयमेव सम्बन्धः अत्र बोध्यते इति। कुत्रचित् निर्णयो भवति। यथा एकम् उदाहरणं प्रदर्शयामि। गोहः उपधायाः, ऊदुपधाया गोहः इति एकं सूत्रं। गोहः इति षष्ठ्यन्तं। गोहः उपधायाः इत्यत्र अन्वयः अस्ति। अत्र षष्ठी कस्मिन् अर्थे इत्युक्ते अवयवावयविभावरूपसम्बन्धे। गोः इति रूपं वर्तते, तत्र उपधा एकः अवयवः भवति। गोः इति अवयवी, उपधा तस्य अवयवः। अत्र गोहः उपधा इत्यत्र या षष्ठी वर्तते तत्र अवयवावयविभावसम्बन्धः ज्ञातः। तादृशस्थलं त्यज्यताम्। यत्र षष्ठ्यर्थः सम्बन्धः पूर्वं निर्धारितो न भवति, सम्बन्धविशेषः निर्धारितो न भवति, तादृशस्थले इदं परिभाषासूत्रं नियमं करोति, प्रवर्तते। इदं परिभाषासूत्रं षष्ठी, एतादृशषष्ठी अत्र ग्राह्या। यस्याः सम्बन्धविशेषः अर्थः निर्धारितो न भवति, तादृशषष्ठी स्थाने योगा भवति। स्थाने इति शब्देन योगः यस्याः सा स्थाने योगा।
एतादृश षष्ठी स्थाने इति शब्देन युक्ता भवति इत्यर्थः। एवञ्च यत्र षष्ठ्याः अर्थविशेषो न ज्ञायते न निर्धारितो भवति तस्मिन् स्थले स्थाने इति एकं पदं योजनीयम् अध्याहर्तव्यम् इति परिभाषायाः फलितार्थः। इकः स्थाने एवञ्च इकस्थाने इकः स्थाने किं भवति? किमपि भवति। इकस्थाने यण् भवति। इकस्थाने यण् भवति। एकस्य स्थाने अपरः भवति चेत् सः आदेशः इति उच्यते। इकस्थाने यण् भवति। इकस्थाने यण् आदेशो भवति। अचि इति सप्तमी वर्तते। एतदर्थमपि एकं परिभाषासूत्रम् आवश्यकं भवति। तस्मिन् इति निर्दिष्टे पूर्वस्य परिभाषायाः अयमर्थः। तस्मिन् इति निर्दिष्टे, तस्मिन् इति सप्तम्यन्तस्य अनुकरणं। तस्मिन् इति निर्देशो नापेक्षते, सप्तम्यन्तनिर्देशः अपेक्षते। अचि इति सप्तम्यन्तनिर्देशो भवति किल। यदा सप्तम्यन्तनिर्देशः वर्तते कस्यचित् वर्णस्य तदा अनेन सूत्रेण विधीयमानं कार्यं पूर्वस्य भवति इति ज्ञातव्यम्। पूर्वस्य नाम कस्मात् पूर्वस्य? सप्तम्यन्तपदेन निर्दिष्टो यः भवति तस्मात् पूर्वस्य। अचि इति सप्तम्यन्तं पदम् अत्र वर्तते। एवञ्च सप्तम्यन्तपदेन निर्दिष्टो वर्णः भवति अच्। तर्हि अनेन सूत्रेण विधेयः यण् अचः पूर्वः यः इक् भवति तस्य स्थाने भवति। एवञ्च अचः पूर्वः अव्यवहितपूर्वः यः इक् तस्य स्थाने एव अयं यण् आदेशो भवति। तर्हि समग्रः सूत्रार्थः एवम् आयातः। इकः स्थाने यण् स्यात् अचि परे। सौलभ्यार्थम् अचि परे इति उच्यते। परिभाषानुसारेण अचः पूर्वस्य इकः स्थाने यण् स्यात् संहितायाम् इति वक्तव्यम्। अचः पूर्वस्य इकः स्थाने यण् आदेशः स्यात् संहितायाम् इति। परन्तु सौकर्यार्थं प्रचलनम् एवं वर्तते। कथम्? इकस्थाने यण् स्यात् अचि परे संहितायां विषये। समीचीनम्। एवञ्च किं जातम्? अनेन सूत्रेण यण् आदेशो विधीयते। तदा स च आदेशः कस्य स्थाने विधीयते? इकः स्थाने इ उ ऋ ल एतेषां वर्णानां स्थाने। तदपि कदा विधीयते? यदा ततः परः अच् भवति तदा अयं यण् आदेशः भवति। सूत्रार्थो ज्ञातः। इतः परम् उदाहरणं द्रष्टव्यमस्ति। किम् उदाहरणं भवतु? शुद्ध्युपास्यः पारंपरिकम् उदाहरणं। ठीक है। शुद्ध्युपास्यः इत्युवाच सर्वं भवति। शुद्ध्युपास्यः इति उच्यते चेत् तत् समस्तं पदम्। सुधीभिः उपास्यः शुद्ध्युपास्यः परमात्मा। एवञ्च तत् समस्तं पदं वर्तते। तत्रापि इयमेव प्रक्रिया। इत्युवाच इति उच्यते चेत् इति उवाच। अत्र पश्यन्तु, इति इत्यत्र प्रथममेव एकः इकारः वर्तते, इक्। तस्मिन् इकारे इदं सूत्रं न प्रवर्तते। कस्मात्? भवन्तः कथयन्तु, कुतः न प्रवर्तते? इत्युवाच, इति उवाच यदि सन्धिविच्छेदः क्रियते इति उवाच इति वर्तते। इति इति प्रथमः यः इकारः तत्र इदं सूत्रं यणादेशं न करोति। कुतो न करोति? परतः अच् नास्ति। इकारात् परः, तस्मात् परः वर्णः कः? तकारः।
तकारः अच् भवति किं न भवति अतः इति पदे इति तदेव प्रथमः आकारः नाम इति तकारः अच् न एवञ्च अचः पूर्वः न भवति अयम् इकारः तस्मात् इदं सूत्रं तत्र न प्रवर्तते भवतु इति तकारोत्तरः यः इकारः वर्तते तस्य अनेन सूत्रेण यण् भवति वा न वा अवश्यं भवति कुतः ततः परं वर्तते उकारः उवाच उकारः वर्तते तर्हि उकारः वर्तते चेत् उकारात् पूर्वः भवति अयम् इक् अतः अस्य स्थाने यणादेशो भवति अहम् एकं प्रश्नं करोमि अत्र उकारः अपि इक् शब्देन स्वीकर्तुं शक्यते एवं पूर्वं यः इकारः वर्तते सः अपि अच् भवितुम् अर्हति तर्हि इकारम् अच् पदेन स्वीकृत्य परवर्ती यः उकारः तस्य स्थाने इको यणचीति यणादेशः कुतो न भवति अचि परे न भवति उकारस्य अन्तः एवम् एतदर्थमेव अचि परे तस्मिन्निति निर्दिष्टे पूर्वस्य अत्र उकारः इकारः इति द्वौ अपि इक् प्रत्याहारेऽपि स्तः अच् प्रत्याहारेऽपि स्तः परन्तु अनेन सूत्रेण विधीयमानः यणादेशः पूर्वस्यैव भवति परस्य न तत्र पौर्वापर्यं यदा विचार्यते तत्र इकारः एव अस्मिन् उदाहरणे पूर्वः उकारः एव परः पौर्वापर्ये भेदः नास्ति कोऽपि भेदः नास्ति तस्मात् इदं सूत्रम् इति तकारोत्तर इकारे एव आदेशं करोति न तु ततः परे उकारे इति निश्चितं जातम् भवतु ति इति इकारस्य यण् आदेशः भवति इति जातम् यण् इत्यत्र चत्वारः वर्णाः सन्ति यवरटलण् यवरल यकारः क्रियते चेदपि यणादेश एव वकारः क्रियते चेदपि यण् भवति कः आदेशः भवेत् कथम् अत्र निर्णेयम् प्रयत्नं स्थानेन्तरतमः इकारस्य स्थाने यदि यणादेशः करणीयः तर्हि यण् इति पदेन चतुर्णाम् उपस्थितौ सत्यां तेषां मध्ये कः आदेशः करणीयः इति निर्णयार्थं यस्य स्थाने आदेशः करणीयः तेन सह अत्यन्तं सादृश्यं कस्य वर्तते इति पर्यालोचनीयम् इदमेव स्थानेन्तरतमः यदा कस्यचित् स्थाने आदेशः भवति आदेशाः अनेके भवन्ति कः भवतु इति निर्णयार्थम् अन्तरतमः आन्तरतम्यं नाम सादृश्यं परीक्षणीयम् अत्यन्तसदृशः यः भवति स एव आदेशो भवति इति निर्णयः कर्तव्यः इदानीं य व र ल एतेषु चतुर्षु यण्षु कः यण् अत्र भवेत् इकारस्य स्थाने इति चिन्त्यमाने पश्यन्तु इकारस्य स्थानं भवति ईचु यशानां तालुस्थानं यण् मध्ये तालुस्थानं कस्य वर्तते यकारस्य वर्तते ईचु यशानां तालु रेफस्य मूर्धा वकारस्य दन्तोष्ठं तालु नास्ति य र ल व ल दन्तः तालुस्थानसाम्यं कस्यापि नास्ति यकारं विना अन्यस्य तालुस्थानसाम्यं नास्ति तर्हि किं करणीयम् यकार एव यण् अत्र कर्तव्यः इति निश्चयो जायते एवञ्च इति इकारस्य स्थाने यः यण् आदेशः भवति सः कः भवेत् यकारः निश्चयः क्रियताम् तर्हि इकारस्य स्थाने यकारो जातः इत् उवाच यकार उकारयोर्मेलने यु इति भविष्यति इत्युवाच शुद्ध्युपास्यः तदपि एवमेव इकारस्य उदाहरणं जातं तत्र इकारस्य अचि परे इदानीं किञ्चित् अनुसन्धानं
सिंहावलोकनं कुर्मः इकारस्य अकारे परे अयं यण्णादेशः प्रवर्तते इत्ययम् इति अयं वदति इत्ययं वदति अकारः इत्युक्ते आकारोऽपि ग्राह्यः इकारस्य इकारः परतः वर्तते चेत् तदानीम् अकस्सवर्णे दीर्घः एवञ्च अकस्सवर्णे दीर्घः इत्ययं विधिः अस्य बाधकः भवति इको यणचि इति यणादेशस्य बाधकः परत्वात् बाधकः भवति आद्गुणः इत्यस्यापि सः बाधकः इको यणचि इति यणादेशस्यापि सः बाधकः एवञ्च इकारस्य इकारे परे अनेन सूत्रेण आदेशो न भवति इकारस्य उकारे परे इदानीम् उदाहरणं दृष्टम् उकारे ऋकारे लकारे अग्रे सर्वत्रापि इदं सूत्रं प्रवर्तते एकमेव अपवादस्थलम् इकारस्य इकारे परे अकस्सवर्णे दीर्घः इति सूत्रेण इदं सूत्रं बाध्यते अतः तत्र इदं न प्रवर्तते उकारं पश्यामः उकारादिविषयेपि एवमेव स्थितिः उकारस्य उकारे परे सवर्णदीर्घः एव उकारं वर्जयित्वा अन्यस्मिन् अचि परे इदं सूत्रं प्रवर्तते उदाहरणमेकं पश्यामः वदतु अयं वदतु अयं वदतु इत्यत्र तकारोत्तर उकारः अत्र लक्ष्यः उदाहरणे लक्ष्यं तदेव तस्य स्थाने यणादेशः भवति कुतः ततः परम् अयम् इति अकारः अचि वर्तते अयम् इति अकारात् पूर्वः यः उकारः तस्य स्थाने यणादेशः अत्र कः आदेशो भवतु वकारः इति वक्तव्यं भवति कथम् उकारस्य स्थानम् उपध्मानीयानाम् ओष्ठस्थानं वर्तते ओष्ठस्थानं यण् मध्ये कस्य वर्तते यकारस्य नास्ति वकारस्य तु वर्तते दन्तोष्ठम् इति रेफस्य मूर्धा लकारस्य दन्तः ओष्ठस्थानम् अन्यस्य कस्यापि नास्ति तस्मात् उकारस्य स्थाने वकार एव यणादेशः वदत्वयं पश्यतु अयं पश्यत्वयं पश्यतु अत्र पश्यत्वत्र स्थान आधिक्यं विरोधी न भवति साम्यं तु साम्यं दर्शनीयम् अन्यत्र कुत्रापि नास्ति खलु अन्येषु त्रिषु सर्वथा नास्ति साम्यं तर्हि इदम् अर्ध साम्यम् अस्ति चेदपि पर्याप्तम् सदृशतम इत्यत्र अनेकानि सदृशानि लभ्यन्ते चेत् तत्र अत्यन्तसदृशं यत् तत् अन्यथा एकम् इदमेव सदृशं वा अन्यत् असदृशं चेत् सदृशमेव इदानीम् इक् इति इ उ इति जातं ऋकारस्य स्थाने पश्यामः ऋकारस्य स्थाने कर्तृ नपुंसकलिङ्गं रूपं स्वीकुर्मः कर्तृ इदं इदं कर्तृ कर्तृ इदं कथं कथम् इति चिन्तनीयं कर्तृ इति वर्तते ऋ वर्तते अनन्तरम् इदम् इकारः इकारः अच् अचः पूर्वः भवति ऋकारः तस्य स्थाने यणादेशः करणीयः यण् मध्ये किं स्यात् समीचीनं विवक्तं समीचीनं ऋ इत्यस्य स्थाने रेफः एव कुतः ऋ टु रषाणां मूर्धस्थानसाम्यं वर्तते यकारस्य वकारस्य लकारस्य च तथा नास्ति एवञ्च रेफ एव भवति तर्हि किं भवति कर्तृ इत्यत्र कर्तृ इति पूर्वमेव एकः रेफः वर्तते अनन्तरं तकारः तकारोत्तरं पुनः रेफः आगतः
कर्तृदम् मास्तु कर्तृपदं त्यज्यताम् अन्यत् किमपि विधातृ इदं विधातृदम् भर्तृ अयं भर्तृ भर्तृदं भर्त्रयम् भर्तृ इति पूर्वस्थम् अनन्तरम् अयम् इति किञ्चित् आरभ्यते अकारः एवञ्च ऋकारस्य स्थाने रेफः रेफादेशः भवति भवद्भिः किं चिन्तितं पूर्वम् आद्गुणः इत्यत्र यदा ऋकारस्य स्थाने गुणादेशो भवति तदा उरण् रपरः इति प्रवर्तते तद्वत् अत्र उरण् रपरः इति कुतो न प्रवर्तते प्रवर्तेत इति चिन्तितम् परन्तु कथं तत् सूत्रं प्रवर्तते इति चिन्तनीयम् कुतः न प्रवर्तते इति तु निश्चितं कुतः न प्रवर्तते इति ज्ञातव्यम् तस्य सूत्रस्य अर्थः भवति ऋकारस्य स्थाने यः अण् विधीयते सः रपरसन् प्रवर्तते अण् अण् इत्युक्ते अ इ उ एते त्रयः एव वर्णाः अत्र विधेयः यण् अण् अत्र ऋकारस्य स्थाने यण् विधीयते अण् न यण् अण् मध्ये आयाति वा न आयाति यदा ऋकारस्य स्थाने अण् भवति तदा रपरसन् भवति इति उक्तम् अकारः इकारः उकारो वा ऋकारस्य स्थाने यत्र आदेशरूपेण आगच्छति तदा अर् इर् उर् इति आगच्छति अत्र तु अण् नास्ति अतः तत् सूत्रं न प्रवर्तते एवञ्च ऋ इति ऋकारस्य स्थाने रेफः अनन्तरम् इदम् इकारः वर्तते चेत् रिदं कर्तृदम् अवशिष्टः अंशः अवर्णः एकः ल इक् मध्ये लिकारः एकः अवशिष्टः अस्ति लिकारस्य अनन्तरं किञ्चित् वर्तते ल आकृतिः आकृतिः आ वर्तते आकारात् पूर्वं लिकारः तस्य यणादेशः यण् मध्ये लकारो वर्तते ल इति अचः इकः स्थाने लकारः आदेशः लकारः इति यत्र उच्यते तत्र अकारं विना केवलं व्यञ्जनस्वरूपं स्वीकर्तव्यम् अकारस्य ग्रहणं नास्ति अकारः उच्चारणार्थम् अन्यथा क्लेशो भवेत् उच्चारणे तस्मात् अकारेण सह उच्चार्यते लकारः इति परन्तु स्वीकारस्तु व्यञ्जनमात्रस्य तर्हि ल इत्यस्य स्थाने ल् इति जातम् आकृतिः इति अग्रे वर्तते लाकृतिः समीचीनम् आकृतिः इति अर्थः ल इति एवं वर्तते खलु आकृतिः एतादृश आकारेण किञ्चित् वर्तते इति चिन्तिता सः पदार्थः लाकृतिः यदा कदा कृष्णस्य रूपं भवति वंशीवादने लिकाराकारेण इदानीम् अस्माभिः किं ज्ञातम् इ उ ऋ ल एतेषां वर्णानाम् अचिपरे कः सन्धिः भवति सामान्यतः सन्धिः कः भवति इति ज्ञातम् इतः परं किं ज्ञातव्यमस्ति इक् इत्यस्य अनन्तरं कः वर्णः अवशिष्टः अस्ति ए ओ ऐ औ एते वर्णाः अवशिष्टाः सन्ति तर्हि ए ओ ऐ औ इति चतुर्णां यदा अच् आयाति परतः तदा कः सन्धिर्भवति इति इदानीं ज्ञायते तत्र सूत्रं भवति एचो यवा यावः विधिसूत्रमिदम् एचः अयवा यावः इति पदद्वयम् एचः इति का विभक्तिः षष्ठी विभक्तिः एचः स्थाने आदेशः भवेत्
स्थाने इति कथं लभ्यते? स्थाने षष्ठी स्थाने योग, षष्ठी स्थाने योग इत्यनेन स्थाने इति लब्धम्। एचः स्थाने अयवायावः इति प्रथमा बहुवचनान्तम्। अत्र द्वन्द्वसमासः वर्तते। अय अय ऐ अब आय आव इति चतुर्णां द्वन्द्वसमासः। अय अव आय आव, आयवायाव शब्दः आयाति, तस्य बहुवचने अयवायावः। द्वन्द्वसमासः इदानीं निष्कासनीयः, समासो मास्तु, व्यासः क्रियताम्। अय अव आय आव इति चत्वारः आदेशाः भवन्ति। कस्य स्थाने? एचः स्थाने। तत्र एचः चत्वारः भवन्ति। ए ओ ऐ औ एते चत्वारः वर्णाः एच् प्रत्याहारस्थाः भवन्ति। एचः स्थाने विधीयमानाः आदेशाः अपि चत्वारः, अय अव आय आव इति। तर्हि अत्र एकं समत्वं, साम्यम् आगतं, संख्यया साम्यं। यत्र एवं द्वयोः संख्यया साम्यं सूत्रे आयाति, तत्र एका परिभाषा प्रवर्तते, यथा संख्यम् अनुदेशः समानाम्। यस्मिन् विधिसूत्रे द्वयोः समसंख्यता प्राप्नोति, तत्र यथासंख्यं सः विधिः प्रवर्तते इति ज्ञातव्यम्। यथासंख्यम् इत्यस्य कोऽर्थः प्रथमस्य प्रथमं, द्वितीयस्य द्वितीयं, तृतीयस्य तृतीयं, चतुर्थस्य चतुर्थम्। भवद्भिः अत्र क्रमः मनसि करणीयः। एच् इत्यत्र ए ओ ऐ औ, ए इति प्रथमाक्षरम्, ओ द्वितीयाक्षरम्, ए ऐ ओ औ न, अयं क्रमः अत्र आवश्यकः। ए ओ ऐ औ आदेशे आय, प्रथमः आदेशः आय, अयमेकारः, एकारस्य अय। ततः परं किं वर्तते? ओ, ओकारस्य द्वितीयः आदेशः अव्। तृतीयः भवति ऐकारः, तस्य स्थाने आय। चतुर्थः भवति औकारः, तस्य स्थाने आव्। एवञ्च एते आदेशाः, एकारस्य अयादेशः, ओकारस्य अवादेशः, ऐकारस्य आयादेशः, औकारस्य आवादेशः, अनेन सूत्रेण एते आदेशाः विधीयन्ते। कदा? इको यण् अचि इति सूत्रात् अचि इति अनुवर्तते, संहितायाम् इति अधिकारः वर्तते। अचि इति सप्तम्यन्तनिर्देशात् अचि परे, अर्थात् अचः पूर्वस्य एचः स्थाने एते आदेशाः। यत्र अच् पश्चात् वर्तते, पूर्वम् एच् भवति, तदा एचः स्थाने एते आदेशाः भवन्ति। संहिता विषये सूत्रार्थः जातः, अयमेव सूत्रार्थः। एचः अचि परे क्रमेण अय अव आय आव एते आदेशाः स्युः। सूत्रार्थः अयम्, एचो यवायावः। उदाहरणं पश्यन्तु। हरे इह, हरे आगच्छ, उभयमपि उदाहरणं। हरे एकारान्तं पदम्, ए वर्तते। आगच्छ परवर्ती वर्णः आकारः अच्, पूर्वम् एकारः पश्चात् अच् वर्तते। तर्हि एकारस्य स्थाने कः आदेशः भवेत्? अय आदेशः। हरय आगच्छ, हरयागच्छ। हरयागच्छ इति समीचीनं रूपमेव। एतादृशं रूपम् इष्यते एव। अत्र वैकल्पिकम्
अपरमपि रूपं वर्तते किं तद् रूपं यकारलोपयुक्तं रूपं तत्र सूत्रम् एकं वर्तते तत् इदानीं मास्तु यथा क्रमेण सर्वम् उक्त्वा अनन्तरं शाकल्यलोपः उच्यते हरया गच्छ इदम् एकमेव रूपम् अस्तु पश्चात् हर आगच्छ इत्यपि भविष्यति एवं गुरो इह आगच्छ गुरो इह ओकारः वर्तते पश्चात् इकारः अत्र किं भवेत् ओकारस्य स्थाने अवादेशः गुरविह भवद्भिः किञ्चित् उदाहरणम् उचितम् सिद्धः नौवकः पौवकः नौवकः पौवकः इत्युक्ते तत् एकस्मिन् पदे भवति अस्तु पृथक् पदं स्वीकृत्य तत् उदाहरणं भवत्येव नायकः पावकः प्रसिद्धः अस्ति यतः एधते एकारान्तं पदम् इतः परम् अजादि किञ्चित् पदं वदन्तु अकारः मास्तु अकारं विना अन्यः कोऽपि वर्णः स्वीक्रियताम् एधते इह ठीक भवतु एधते इह कः सन्धिः भवेत् एधते एच् एकारः वर्तते ततः परम् अच् अस्ति तर्हि अस्य सूत्रस्य प्रवृत्तियोग्यता आयाति ऐ इति आदेशः किं भवेत् एधत इह ओकारान्ततया किञ्चित् भवतु भो आगच्छ भो आगच्छ मास्तु तत्र किं वर्तते भोस् इति शब्दः केवल ओकारान्तः न प्रभो उन्मत्तं मां पाहि प्रभो उन्मत्तं भवितुमर्हति अवादेशः अत्र भवितुम् अर्हति प्रभवोन्मत्त इति भवेत् परन्तु प्रयोगः न उपलभ्यते न उपलभ्यते तत्र प्रभो इति सम्बोधनात्मकः भवति इदानीम् ऐकारं पश्यामः किमपि ऐकारान्तं तस्मै इदं तस्मै इदम् ऐकारः अत्र पूर्वं वर्तते ऐकारस्य स्थाने आय इति आदेशः भवेत् किं स्यात् तस्माय इदं तस्मायिदम् एवमेव औकारः तौ एव तावेव इदं प्रसिद्धं किल तावेव तावेव आवादेशो जातः उभौ अपि उभावपि औकारस्य स्थाने अवादेशः ऐकारस्य स्थाने आयादेशः औकारस्य स्थाने आवादेशः ओकारस्य स्थाने अवादेशः एकारस्य स्थाने आयादेशः अचिपरे उदाहरणानि परिशीलनीयानि स्वयं यत्र यत्र अवकाशः लभ्यते पठनावसरे सन्धिः आगच्छति तत्र इदं सूत्रं केन सूत्रेण सन्धिः जातः इति स्वयं परिशीलनीयं वर्तते इदानीं किं जातम् अचः अचिपरे सामान्यतः यः सन्धिः विहितः
सः अस्माभिः ज्ञातः। आकारात् प्रभृति ओकार औकार पर्यन्तं प्रत्येकम् एकैकस्यापि वर्णस्य अच् यदि परतः आयाति तर्हि कीदृशः सन्धिर्भवति इति अयं विषयः ज्ञातः। तर्हि सामान्य अच् सन्धिज्ञानम् अस्माभिः सम्प्राप्तम्। अत्र स्थापयामः।